च मे दस च मे बलं च मे जगे जगवन्तां मा ओज च मे साच मात्मा च मे चानु च मे सर्व च मे परम च मे स्तीनि च मे प्रभुंगे च मे शरीराणि च मायु च मे जरा च मे जगे जगवन्तां मा जयं च माधिपतिं च मे मन्यु च मे भाम च मे मच्च मे वच्च मे जयमानिमा च मे वरिमा च मे वरिकिमा च मे द्रादिमा च मे प्रधं च मे प्रधे च मे जगे जगवन्तां मा सतीं च मे ता च मे जगच्च मे धनं च मे विस्वं च मे मा च मे कीटा च मे मोद च मे जातं च मे जनिगमानं च मे सोक्तं च मे सुकृतं च मे जगे भगवन्तां मार्यतं च मे मृतं च मे च्मं च मे नामय च मे जीवातुश्च मे दीर्घायतमं च मे नमित्रं च मे भयं च मे सुखं च मे सैनं च मे सुखा च मे सुदिनं च मे यन्दा च मे धरदा च मे जेम च मे धरति च मे विद्वं च मे मा च मे संवि च मे ज्ञात्रं च मे सोच मे प्रदोच च मे शीलं च मे लय च मे जगे भगवन्तां मा सं च मे मयं च मे प्रियं च मे नुकाम च मे काम च मे सौमन च मे भगत च मे श्रवणं च मे द्रे च मे वसी च मे यश मे जगे भगवन्तां मा ऊर्ज च मे शून्यता च मे वै च मे रस च मे कृतं च मे मधु च मे शक्ति च मे सवीति च मे गर्ग च मे विष्टि च मे चैत्रं च महोद्विद्यं च मे येन वन्दां मा राय च मे पुष्टं च मे पुष्टि च मे प्रभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुलयं च मे चितं च मे जगे भगवन्तां मा वितं च मे वेद्यं च मे भूतं च मे